ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने एकोनशीतितमः श्लोकः। तस्य सम्बन्धः तस्मात् सम्यगेवाभिहितं न ज्ञानकर्मणोः समुच्चयः इत्युपसंह्रियते। तस्मात् पूर्वोक्तेभ्यः हेतुभ्यः ज्ञानकर्मणोः समुच्चयः न संभवति इति सम्यगेवाभिहितम् इति उपसंह्रियते। इदानीं ज्ञानकर्मसमुच्चयखण्डनम् उपसंह्रियते। श्लोकः तमोङ्गत्वं यथा भानोः अग्नेः शीताङ्गता तथा वारिणश्चोष्णता यद्वत् ज्ञानस्यैवं क्रियाङ्गता। यथा भानोः तमोङ्गत्वं न संभवति, यथा च अग्नेः शीताङ्गता न संभवति। अग्निः कदाचित् शैत्येन सह स्थातुं नार्हति। क्वचित् अग्निरप्यस्ति शैत्यमप्यस्ति इति न भवति। अग्निरस्ति चेत् तत्र औष्ण्यमेव तिष्ठति, न तु शैत्यम्। अग्नेः शैत्यस्य च सहभावः कदाचिन्न भवितुमर्हति। कुतः? विरोधात्। यद्वत् वारिणः उष्णता, वारिणः उष्णता कदाचिन्न भवति। वारि जलं सर्वदा शीतलमेव भवति। शैत्यं तस्य स्वभावः, तस्मात् तस्य स्वाभाविकम् औष्ण्यं कदाचिन्न भवितुमर्हति। एवं ज्ञानस्य क्रियाङ्गता अपि कदाचिन्न संभवति इत्यभिप्रायः। तत्र दृष्टान्तत्रयम् उपस्थापितं वर्तते। त्रयः दृष्टान्ताः। कुतः इत्युक्ते तत्र व्याख्यानं ज्ञानस्य कर्माङ्गत्वाभावे कर्मणश्च ज्ञानाङ्गताभावे समसमुच्चयाभावे च दृष्टान्तत्रयम्। तत्र प्रथमः दृष्टान्तः ज्ञानस्य कर्माङ्गत्व अभावं प्रतिपादयति। ज्ञानं कर्मणः अङ्गं न भवति इत्यत्र प्रथमः दृष्टान्तः। यथा भानुः सूर्यः कदाचित् तमसः अंगत्वं न प्राप्नोति।
सूर्यः तमसः अंगत्वं कदाचिन्न प्राप्नोति तथैव ज्ञानं कर्मणः अंगत्वं न प्राप्नोति इति प्रथमः दृष्टान्तः। द्वितीयः दृष्टान्तः कर्मणश्च ज्ञानांगताभावे यथा वह्नेः शीतांगता नास्ति, वह्निः शीतांगत्वं न प्राप्नोति, शीतस्य अंगत्वं कदाचित् वह्निर्न प्राप्नोति, तथैव कर्म ज्ञानस्य अंगत्वं न प्राप्नोति इति द्वितीयः दृष्टान्तः। तत्र समुच्चये पक्षत्रयम् अभिहितमभूत्। ज्ञानं प्रधानं कर्म गौणम् इति एकः पक्षः, ज्ञानं गौणं कर्म प्रधानम् इति द्वितीयः पक्षः, उभयोः समप्राधान्यम् इति तृतीयः पक्षः। अत्र ज्ञानं प्रधानं न कर्म प्रधानं ज्ञानं गौणम् इत्येतत् प्रथमेन दृष्टान्तेन निराक्रियते। प्रथमः समुच्चयवादः प्रथमेन दृष्टान्तेन निराक्रियते। द्वितीयः पक्षः कीदृशः? कर्म गौणं ज्ञानं प्रधानम् इति द्वितीयः पक्षः। सः द्वितीयेन दृष्टान्तेन निराकृतो भवति। एवं वारिणश्च उष्णता इति तृतीयेन दृष्टान्तेन तृतीयः पक्षः, उभयोः समप्रधानभावः। ज्ञानं कर्म एतद्द्वयम् अपि समं भवति, समप्राधान्यं भवति एतयोर्द्वयोरपि इति तृतीयः पक्षः। एवं तृतीयः अपि पक्षः निराकृतो भवति तृतीयेन दृष्टान्तेन। एवं दृष्टान्तत्रयं प्रदर्शितं वर्तते। अत्र ज्ञानस्य एवं क्रियाङ्गता इति चतुर्थे पादे क्रियाङ्गता इति शब्दो वर्तते। तस्य द्वेधा समासः करणीयः। क्रियाङ्गता इत्यस्य द्वेधा व्याख्यानं करणीयं। कथं व्याख्याने क्रियाङ्गता इत्यत्र क्रियां प्रति अंगता इति एकं व्याख्यानं, क्रियां प्रति अंगता क्रियाङ्गता इति, क्रियायाः अंगता क्रियाङ्गता इति तत्पुरुषसमासः कर्तुं शक्यते। क्रियायाः अंगता अथवा क्रियायाः अंगं क्रियाङ्गं तस्य भावः क्रियाङ्गता इति षष्ठी तत्पुरुषः कर्तुं शक्यते। तदा किं भवति? ज्ञानं गौणं कर्म प्रधानम् इति पक्षः आयाति। सः पक्षोऽपि निराकृतो भवति। अपरं व्याख्यानं क्रिया अंगम् अस्य इति क्रियाङ्गता, बहुव्रीहिसमासः। क्रिया अंगम् अस्य इति क्रियाङ्गं तस्य भावः क्रियाङ्गता इति बहुव्रीहिसमासः। एवं सति क्रिया अंगम् इत्युक्ते कर्म अंगं ज्ञानं प्रधानम् इति पक्षः आयाति। एवं द्वेधा व्याख्यानं कृतम्। उभयोरपि पक्षयोः ग्रहणार्थं क्रियाङ्गता इत्यस्य द्वेधा व्याख्यानं क्रियते।
एवं युक्तिभिः सह ज्ञानकर्मणोः समुच्चयः निराकृतो भवति। इदानीम् अग्रिमस्य भागस्य सम्बन्धः यथोक्तोपपत्तिबलेनैव पूर्वपक्षस्योत्सारितत्वात् वक्तव्यं नावशेषितम् इत्यतः प्रतिपत्तिकर्मवत् पूर्वपक्षपरिहाराय यत्किञ्चिद् वक्तव्यम् इत्यतः इदम् अभिधीयते इति सम्बन्धः। तत्र श्लोकः 80तमः श्लोकः। मुक्ते क्रियाभिः सिद्धत्वात् आदित्या मुक्ते क्रियाभिः सिद्धत्वात् इत्याद्यनुचितं बहु यदभाणि तदन्यायं यथा तदधुनोच्यते इति। अत्र व्याख्यानं केवलकर्मणां ज्ञानसमुच्चितानां वा मोक्षसाधनत्वस्य निराकरणात् ज्ञानस्यैव मोक्षसाधनत्वं सिद्धम्। इतः पूर्वं केवलकर्मणां मोक्षसाधनं निराकृतं, मोक्षसाधनत्वं निराकृतम्, अपि च ज्ञानसमुच्चितानां च कर्मणां मोक्षसाधनत्वं निराकृतम्। तस्मात् पारिशेष्यन्यायेन किं सिद्धं भवति इति चेत् ज्ञानस्यैव मोक्षसाधनत्वं सिद्धम्। यदि कर्ममोक्षसाधनं न भवति, ज्ञानसमुच्चितं कर्मापि मोक्षसाधनं न भवति, तर्हि ज्ञानमेव केवलं मोक्षसाधनं भवति इत्येतत् सिद्धम्। तस्मात् पूर्वपक्षिणा यत् पूर्वमभिहितं तत् अर्थान् निराकृतमेव भवति। तथापि उत्तरग्रन्थसन्दर्भेण पूर्वपक्षिणः उक्तयः निराक्रियन्ते। तस्य किं प्रयोजनम् इति कश्चन पृच्छेत्। यत् पूर्वमेव निराकृतं तस्य भूयोपि निराकरणं किमर्थम् इति चोद्यस्य अवसरो वर्तते। तत्र किम् उत्तरग्रन्थसन्दर्भेण किं प्रयोजनम् इत्याशङ्क्य इति आशङ्का। तस्य उत्तरं प्रमेयस्य उपपादितत्वे अपि तदुक्तीनाम् अनिराकरणे तत्पक्षो न निराकृतः इति मन्दमतीनाम् आशङ्का स्यात्। प्रमेयस्य उपपादितत्वे अपि यद्यपि सिद्धान्तिना ज्ञानकर्मसमुच्चयाभावरूपं वा कर्मणः मोक्षसाधनत्वाभावरूपं वा प्रमेयं पूर्वमेव उपपादितं वर्तते। कर्म मोक्षसाधनं न भवति इति एकः प्रमेयः, ज्ञानकर्मसमुच्चयः न सम्भवति इति अपरः प्रमेयः। एवं प्रमेयस्य उपपादितत्वे अपि तदुक्तीनाम् अनिराकरणे, तदुक्तीनां पूर्वपक्षिणा यद् अभिहितं पूर्वं। कुतः इत्युक्ते
कस्मिन् श्लोके वर्तते? नवमश्लोके। नवमात् श्लोकादारभ्य पूर्वपक्षिणा यदुक्तं वर्तते मुक्तेः क्रियाभिः सिद्धत्वात् इत्येतत् सर्वं पूर्वपक्षिणा उक्तं वर्तते। तदुक्तीनां पूर्वपक्षोक्तीनां एकैकशः अनिराकरणे, क्रमेण अनिराकरणे तत्पक्षो न निराकृतः इति मंदमतीनाम् आशंका स्यात्। पूर्वपक्षिणः यदुक्तं तन्न निराकृतम् इति मंदमतीनां, मंदबुद्धीनां केषाञ्चित् आशंका स्यात्। यद्यपि अर्थतः पूर्वपक्षिणः उक्तयः निराकृताः एव एतावता ग्रन्थसन्दर्भेण, तथापि तदुक्तयः प्रत्येकम् उद्दिश्य न निराकृताः इति कृत्वा मंदमतीनाम् एवम् आशंका स्यात्, तदुक्तयः न निराकृताः इति। तस्मात् तन्निवृत्तये, तदाशंकानिवृत्तये, मंदमतीनां या आशंका जायेत तस्याः आशंकायाः निवृत्तये तदुक्तीनां पूर्वपक्षोक्तीनां क्रमेण खण्डनाय उत्तरग्रन्थः इत्याह। पूर्वपक्षिणा यदुक्तं यत्किञ्चिदुक्तं तस्य क्रमशः खण्डनार्थम् उत्तरग्रन्थसन्दर्भः इत्याह। यथोक्तेति मूले यथोक्तोपपत्तिबलेन एव पूर्वपक्षस्य उत्सारितत्वात् पूर्वोक्ताः याः उपपत्तयः सन्ति तासां बलेन एव पूर्वपक्षोक्तयः अर्थादुत्सारिताः भवन्ति, अर्थादपलपिताः भवन्ति। तथा तस्मात् वक्तव्यं न अवशेषितम्। पूर्वपक्षिणः विषये इतोपि किञ्चित् वक्तव्यं वस्तुतः नास्ति। तस्य पूर्वमेव निराकृतत्वात् तद्विषये किञ्चित् वक्तव्यं न अवशेषितम् इत्यतः। तस्मात् यद्यपि वक्तव्यं नावशेषितं तथापि तदुक्तीनां क्रमशः खण्डनं करणीयम् इति वादनियमम् अवलम्ब्य, वादस्य कश्चित् नियमो वर्तते। पूर्वपक्षिणा यदुक्तं तस्य क्रमेण खण्डनं करणीयम् इति तद् नियमम् अवलम्ब्य इदानीं भूयोपि क्रमशः निराक्रियते। तत्र कश्चित् दृष्टान्तः प्रतिपत्तिकर्मवत् इति। प्रतिपत्तिकर्म इति यज्ञेषु किञ्चित् कर्म वर्तते। तत्कथमित्युक्ते यज्ञे किञ्चित् द्रव्यम् उपयुक्तं वर्तते। यज्ञे उपयुक्तस्य कस्यचित् द्रव्यस्य परित्यागः प्राप्तः। यत् पूर्वमेव यज्ञे उपयुक्तं तस्य परित्यागः करणीयः इत्यत्र किञ्चित् प्रमाणं नापेक्षितं। तस्य परित्यागः प्राप्तः एव। यथा कस्याञ्चित् पूजायां पुष्पाणि उपयुक्तानि, तानि उपयुक्तानि पुष्पाणि
ಪರಿತ್ಯಾಜ್ಯಾನಿ ಇತ್ಯೇತತ್ತು ಪ್ರಾಪ್ತಮೇವ. ಉಪಯುಕ್ತಸ್ಯ ಪುಷ್ಪಸ್ಯ ಪರಿತ್ಯಾಗಃ ಕರಣೀಯಃ ಇತಿ ವಿಧಿರ್ನಾಪೇಕ್ಷತೆ. ಯತ್ ಪುಷ್ಪಂ ಉಪಯುಕ್ತಂ ತಸ್ಯ ಪರಿತ್ಯಾಗಃ ಕ್ರಿಯತಾಂ ಇತಿ ವಿಧಿರ್ನ ಅಪೇಕ್ಷಿತೋ ವರ್ತತೆ. ತತ್ತು ವಿಧಿಂ ವಿನೈವ ವಿಧಿಮಂತರೇಣೈವ ಪ್ರಾಪ್ತಂ ಭವತಿ, ತಸ್ಯ ಪರಿತ್ಯಾಗಃ ಪ್ರಾಪ್ತೋ ಭವತಿ. ತಥಾಪಿ ಕಸ್ಮಿಂಶ್ಚಿದ್ ಯಜ್ಞವಿಶೇಷೆ ಯತ್ಕಿಂಚಿತ್ ದ್ರವ್ಯಂ ಉಪಯುಕ್ತಂ ವರ್ತತೆ ತಸ್ಯ ಪರಿತ್ಯಾಗಃ ಕಥಂ ಕರಣೀಯಃ ಇತ್ಯೇತದ್ ವಿಧೀಯತೆ. ಅಸ್ಯ ದ್ರವ್ಯಸ್ಯ ಏವಂ ಪರಿತ್ಯಾಗಃ ಕರಣೀಯಃ ಇತಿ ಕಸ್ಮಿಂಶ್ಚಿದ್ ಯಜ್ಞೆ ವಿಧೀಯತೆ. ಅಯಮೇವ ಪರಿತ್ಯಾಗರೂಪಃ ಇದಮೇವ ಪರಿತ್ಯಾಗರೂಪಂ ಕರ್ಮ ಪ್ರತಿಪತ್ತಿಕರ್ಮ ಇತ್ಯುಚ್ಯತೆ. ಯಜ್ಞೆ ಉಪಯುಕ್ತಸ್ಯ ವಿಧ್ಯನುಸಾರೇಣ ಪರಿತ್ಯಾಗಃ ಪ್ರತಿಪತ್ತಿಕರ್ಮ ಇತ್ಯಭಿಧೀಯತೆ. ತತ್ರ ಕಿಂಚಿತ್ ದೃಷ್ಟಾಂತಂ ಕಶ್ಚಿತ್ ದೃಷ್ಟಾಂತಃ ವ್ಯಾಖ್ಯಾನೆ ಪ್ರದರ್ಶಿತಃ. ಉಪಯುಕ್ತಸ್ಯ ದ್ರವ್ಯಸ್ಯ ಪರಿತ್ಯಾಗೆ ಚಾತ್ವಾಲೆ ಕೃಷ್ಣವಿಷಾಣಂ ಉತ್ಸೃಜೇದಿತಿ ನಿಯಮವತ್. ಉಪಯುಕ್ತಸ್ಯ ದ್ರವ್ಯಸ್ಯ ಪರಿತ್ಯಾಗೆ ಕಶ್ಚನ ನಿಯಮಃ ಕೀದೃಶಃ ಇತಿ ಚೇತ್ ಚಾತ್ವಾಲೆ ಕೃಷ್ಣವಿಷಾಣಂ ಉತ್ಸೃಜೇದಿತಿ ನಿಯಮವತ್. ಚಾತ್ವಾಲೆ, ಚಾತ್ವಾಲೋ ನಾಮ ಕಶ್ಚನ ಗರ್ತವಿಶೇಷಃ, ಘಾತವಿಶೇಷಃ. ಯಜ್ಞಸಮಯೇ ಕಶ್ಚನ ಗರ್ತಃ ಖನ್ಯತೆ, ಸಹ ಗರ್ತಃ ಚಾತ್ವಾಲಃ ಇತ್ಯುಚ್ಯತೆ. ಕಸ್ಮಿಂಶ್ಚಿದ್ ಯಜ್ಞವಿಶೇಷೆ ಕಂಡೂಯನಾರ್ಥಂ ಕೃಷ್ಣವಿಷಾಣಃ, ಕೃಷ್ಣವಿಷಾಣಃ ಇತ್ಯುಕ್ತೆ ಕೃಷ್ಣಮೃಗಸ್ಯ ವಿಷಾಣಃ ಶೃಂಗಃ ಸಹ ಉಪಯುಜ್ಯತೆ. ಕುತಃ ಉಪಯುಜ್ಯತೆ? ಯಜ್ಞಸಮಯೇ ಯಜಮಾನೇನ ಕಂಡೂಯನಂ ಕರಣೀಯಂ ಚೇತ್, ಗಾತ್ರಸ್ಯ ಸ್ವಕೀಯಸ್ಯ ಶರೀರಸ್ಯ ಕಂಡೂಯನಂ ಕರಣೀಯಂ ಚೇತ್, ಘರ್ಷಣಂ ಕರಣೀಯಂ ಚೇತ್ ತತ್ರ ಹಸ್ತೇನ ಘರ್ಷಣಂ ನ ಕರಣೀಯಂ, ಕಿಂತು ಕೃಷ್ಣವಿಷಾಣೇನ ಕಂಡೂಯನಂ ಕರಣೀಯಂ ಇತಿ ವಿಧಿರ್ವರ್ತತೆ. ಇದಾನೀಂ ಯಜ್ಞಃ ಸಮಾಪ್ತಪ್ರಾಯೋ ವರ್ತತೆ. ಯದಾ ಯಜ್ಞಃ ಸಮಾಪ್ಯತೆ ತದಾ ತಸ್ಯ ಕಂಡೂಯನಾರ್ಥಂ ಉಪಯುಕ್ತಸ್ಯ ಕೃಷ್ಣವಿಷಾಣಸ್ಯ ಪರಿತ್ಯಾಗಃ ಸ್ವಯಮೇವ ಪ್ರಾಪ್ತಃ. ಕುತಃ ತಸ್ಯ ಕೃಷ್ಣವಿಷಾಣಸ್ಯ ಅನ್ಯತ್ ಪ್ರಯೋಜನಂ ನಾಸ್ತಿ, ತಸ್ಮಾತ್ ತಸ್ಯ ಪರಿತ್ಯಾಗಃ ಪ್ರಾಪ್ತಃ ಏವ. ಏವಂ ಸ್ವಯಮೇವ ಪ್ರಾಪ್ತಃ ಪರಿತ್ಯಾಗಃ ಶಾಸ್ತ್ರೇಣ ವಿಧೀಯತೆ. ಪೂರ್ವಮೇವ ಪ್ರಾಪ್ತಃ ಪರಿತ್ಯಾಗಃ ಶಾಸ್ತ್ರೇಣ ವಿಧೀಯತೆ. ಕಥಂ ವಿಧೀಯತೆ ಇತ್ಯುಕ್ತೆ ತತ್ರ ಕಶ್ಚಿತ್ ನಿಯಮಃ ಕ್ರಿಯತೆ, ಕುತ್ರ ಪರಿತ್ಯಾಗಃ ಕರಣೀಯಃ ಇತಿ. ಚಾತ್ವಾಲೆ, ಚಾತ್ವಾಲನಾಮಕೆ ಗರ್ತವಿಶೇಷೆ ಕೃಷ್ಣವಿಷಾಣಂ ಉತ್ಸೃಜೇತ್, ಕೃಷ್ಣವಿಷಾಣಸ್ಯ ಪರಿತ್ಯಾಗಃ ಕರಣೀಯಃ, ತತ್ರ ವಿಸರ್ಜನಂ ಕರಣೀಯಂ ಇತಿ ನಿಯಮವತ್. ಏವಂ ನಿಯಮೋ ವರ್ತತೆ. ತಥೈವ ಅತ್ರಾಪಿ ದಾರ್ಷ್ಟಾಂತೆ ಅಪಿ ಯದ್ಯಪಿ
पूर्वं यदुक्तं सिद्धान्तिना एतावत्पर्यन्तं यदुक्तं तेनैव पूर्वपक्षिणः उक्तयः निराकृताः भवन्ति, अर्थात् निराकृता भवन्ति। तथापि कश्चित् नियमो वर्तते। कः नियमः इत्युक्ते वादस्य अयं नियमः। यत् पूर्वपक्षिणा उक्तं तस्य क्रमेण एव निरासः करणीयः इति। तस्मादेव पूर्वमेव निराकृतस्य एव इदानीं नियमस्य अनुसरणार्थं भूयोऽपि निराकरणं क्रियते इत्यभिप्रायः। यथा प्रतिपत्तिकर्मणि प्राप्तस्यैव त्यागस्य नियमेन त्यागः विधीयते, तथैव अत्रापि प्राप्तस्यैव निरासस्य भूयोऽपि नियमार्थं नियमपरिपालनार्थं भूयोऽपि निरासः क्रियते इत्यभिप्रायः। स एव दृष्टान्तः प्रतिपत्तिकर्मवत् इति। प्रतिपत्तिकर्मवत् पूर्वपक्षपरिहाराय इत्युक्ते परिहृतस्य एव नियमवशात् परिहाराय यत्किञ्चिद् वक्तव्यं किञ्चिदन्यदपि वक्तव्यं भवति इति इत्यतः इदम् अभिधीयते। श्लोकः तत्र व्याख्यानम् उपयुक्तस्य द्रव्यस्य परित्यागे चात्वाले कृष्णविषाणमुत्सृजेदिति नियमवत् निराकृतेऽपि पूर्वपक्षे यद्यपि पूर्वपक्षः पूर्वमेव निराकृतः तथापि तदुक्तिक्रमनिरासाय तदुक्तीनां क्रमशः निरासाय अयं प्रयत्नः इत्यर्थः। अयं प्रयत्नः इत्युक्ते अग्रिमाः श्लोकाः इत्यर्थः। मुक्तेः क्रियाभिस्सिद्धत्वात् इत्यादि अनुचितं बहु यदभाणि तदन्याय्यं यथा तत् अधुना उच्यते। तत्र अन्वयः यत् मुक्तेः क्रियाभिस्सिद्धत्वात् इत्यादि अनुचितं बहु अभाणि तद्यथा अन्याय्यं तद् अधुना उच्यते इत्यन्वयः। यत् मुक्तेः क्रियाभिस्सिद्धत्वादित्यादि मुक्तेः क्रियाभिस्सिद्धत्वादिति नवमः श्लोकः। अनुचितं बहु पूर्वपक्षिणा अभाणि। पूर्वपक्षिणा बहु अनुचितं अप्रामाणिकं पूर्वपक्षिणा बहु अभाणि उक्तं वर्तते। पूर्वपक्षी अवोचत् तत् यथा अन्यायं तत् कथम् अन्यायं भवति, तत् कथं सम्यक् न भवति, तत् कथं प्रामाणिकं न भवति तत् अधुना उच्यते, तत् इदानीम् उच्यते। पूर्वपक्षोक्तिक्रमेण इदानीम् उच्यते इत्यभिप्रायः।
अग्रिमः श्लोकः तत्र सम्बन्धः योऽयं काम्यानां प्रतिषिद्धानां च त्यागः प्रतिज्ञायते सा प्रतिज्ञा तावन्न शक्यते अनुष्ठातुम्। किं कारणं कर्मणो हि निर्वृत्तात्मनः द्वाभ्यां प्रकाराभ्यां निवृत्तिः सम्भवति। आरब्धफलस्य उपभोगेन अनारब्धफलस्य अशुभस्य प्रायश्चित्तैः इति। तृतीयोऽपि त्यागप्रकारः कर्त्रात्मावबोधात् स तु आत्मज्ञानानभ्युपगमात् भवता नाभ्युपगम्यते। तत्र यानि अनुपभुक्तफलानि अनारब्धफलानि तानि ईश्वरेणापि केनचिदपि न शक्यन्ते परित्यक्तुम्। अथ आरब्धफलानि त्यज्यन्ते तान्यपि न शक्यन्ते त्यक्तुम्। किं कारणम्? अत्र अनिवृत्तेः इति पाठो वर्तते। क्लेशापहारिण्यनुसारेण निर्वृत्तेः इति पाठः साधीयान्। निर्वृत्तेः इति समञ्जसः पाठो वर्तते। तस्मादत्र अस्माभिः स एव पाठः स्वीक्रियते निर्वृत्तेः इति। अनिर्वृत्तं हि चिकीर्षितं कर्म शक्यते त्यक्तुं प्रवृत्तिनिवृत्ति प्रति कर्तुः स्वातन्त्र्यात्। निर्वृत्ते तु कर्मणि तदसंभवात् दुरनुष्ठेयः प्रतिज्ञातार्थः। अशक्यप्रतिज्ञानाच्च न च शक्यते प्रतिज्ञातुं यावज्जीवं काम्यानि निषिद्धानि च कर्माणि न करिष्यामि इति सुनिपुणानाम् अपि सूक्ष्मापराधदर्शनात् प्रमाणाभावाच्च न च प्रमाणमस्ति। मोक्षकामो नित्यनैमित्तिके कर्मणि कुर्यात् काम्यप्रतिषिद्धे च वर्जयेत् आरब्धफले च उपभोगेन क्षपयेत् इति। आनन्त्याच्च न च उपचितानां कर्मणाम् इयत्ता अस्ति संसारस्यानादित्वात्। न च काम्यैः प्रतिषिद्धैर्वा तेषां निवृत्तिरस्ति। शुद्ध्यशुद्धिसाम्ये सति अविरोधात् इति। अत आह न काम्यसन्त्यागो नन्तत्वात् कर्तुमिष्यते निषिद्धकर्मणश्चेह व्यतीतानन्तजन्मसु। व्याख्यानं तत्र अकुर्वतः क्रियाः काम्याः निषिद्धास्त्यजतस्तथा इति यदुक्तं तत्तावन्निराकरोति योऽयम् इति। तत्र पूर्वपक्षिणः उक्तिषु दशमात् श्लोकादारभ्य कर्मणः एव मोक्षसाधनत्वं कथं भवितुमर्हति इत्येतत् पूर्वपक्षिणा प्रतिपादितमासीत्। काम्यानि कर्माणि नानुष्ठेयानि, मुमुक्षुणा काम्यानि कर्माणि नानुष्ठेयानि, निषिद्धानि अपि त्यक्तव्यानि,
ನಿತ್ಯಾನಿ ಏವ ಕರ್ಮಾಣಿ ಅನುಷ್ಠೇಯಾನಿ ತತಃ ನಿತ್ಯಭಿಃ ನಿತ್ಯೈಃ ಕರ್ಮಭಿಃ ಪೂರ್ವೋಪಚಿತಾನಾಂ ಕರ್ಮಣಾಂ ಕ್ಷಪಣಂ ಭವತಿ. ಏವಂ ಸತಿ ಏಕಸ್ಮಿನ್ ಜನ್ಮನಿ ಏವ ಸರ್ವೇಷಾಂ ಕರ್ಮಣಾಂ ಕ್ಷಯಾತ್ ತತಃ ಪರಂ ಕರ್ಮಾಭಾವಾತ್ ಮೋಕ್ಷಪ್ರಾಪ್ತಿರ್ಭವತಿ ಇತ್ಯೇತತ್ ಪೂರ್ವಂ ತತ್ರ ಪೂರ್ವಪಕ್ಷಿಣಾ ಅಭಿಹಿತಮಾಸೀತ್. ಅಕುರ್ವತಃ ಕ್ರಿಯಾಃ ಕಾಮ್ಯಾಃ ನಿಷಿದ್ಧಾಸ್ತ್ಯಜತಸ್ತಥಾ ಇತಿ ಯದುಕ್ತಂ ಯತ್ಪೂರ್ವಪಕ್ಷಿಣಾ ಉಕ್ತಂ ತತ್ತಾವನ್ನಿರಾಕರೋತಿ. ತತ್ ತಾವತ್ ಪ್ರಥಮತಃ ತನ್ನಿರಾಕರೋತಿ. ಯೋಯಂ ಇತಿ ಮೂಲೆ ಯೋಯಂ ಕಾಮ್ಯಾನಾಂ ಪ್ರತಿಷಿದ್ಧಾನಾಂಚ ತ್ಯಾಗಃ ಪ್ರತಿಜ್ಞಾಯತೆ. ಯಹ ತ್ಯಾಗಃ ಕಾಮ್ಯಾನಾಂ ನಿಷಿದ್ಧಾನಾಂಚ ತ್ಯಾಗಃ ಪೂರ್ವಪಕ್ಷಿಣಾ ಪ್ರತಿಜ್ಞಾಯತೆ ಸಾ ಪ್ರತಿಜ್ಞಾ ತಾವನ್ನ ಶಕ್ಯತೆ ಅನುಷ್ಠಾತುಂ. ಸಾ ಪ್ರತಿಜ್ಞಾ ಏವ ಅನುಷ್ಠಾತುಂ ನ ಶಕ್ಯತೆ ಇತ್ಯುಕ್ತೆ ತಥಾ ವಕ್ತುಮೇವ ನ ಶಕ್ಯತೆ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಇಯಂ ಪ್ರತಿಜ್ಞಾ ಏವ ನ ಸಾಧೀಯಸಿ ಭವತಿ. ಕಿಂ ಕಾರಣಂ ಪ್ರತಿಜ್ಞಾ ಕುತಃ ಸಾಧೀಯಸಿ ನ ಭವತಿ ಇತಿ ಪೃಷ್ಟೇ ಸತಿ ತಸ್ಯ ಉತ್ತರಮುಚ್ಯತೆ. ವ್ಯಾಖ್ಯಾನೆ ತತ್ ಕಿಂ ಅನುಷ್ಠಿತಾನಾಂ ಪರಿತ್ಯಾಗಃ ಕಿಂ ವಾ ತದನುಷ್ಠಾನಸ್ಯ ಇತಿ ವಿಕಲ್ಪ್ಯ ಯಹ ಕಾಮ್ಯಾನಾಂ ನಿಷಿದ್ಧಾನಾಂಚ ಪರಿತ್ಯಾಗಃ ಪೂರ್ವಪಕ್ಷಿಣಾ ಪ್ರತಿಜ್ಞಾಯತೆ ಸಹ ಪರಿತ್ಯಾಗಃ ಅನುಷ್ಠಿತಾನಾಂ ವಾ ಅಥವಾ ಅನುಷ್ಠಾನಸ್ಯ ವಾ ಇತಿ. ಇತ್ಯುಕ್ತೆ ಪೂರ್ವಮೇವ ಅನುಷ್ಠಿತಾನಾಂ ಕರ್ಮಣಾಂ ಪರಿತ್ಯಾಗಃ ವಿವಕ್ಷ್ಯತೆ ವಾ ಅಥವಾ ಇದಾನೀಂ ಅನುಷ್ಠೀಯಮಾನಾನಾಂ ಅಗ್ರೆ ಅನುಷ್ಠೀಯಮಾನಾನಾಂ ಕರ್ಮಣಾಂ ಪರಿತ್ಯಾಗಃ ಇತ್ಯುಕ್ತೆ ಅನುಷ್ಠಾನಸ್ಯ ಪರಿತ್ಯಾಗಃ. ಇದಾನೀಂ ಕ್ರಿಯಮಾಣಸ್ಯ ಕರಿಷ್ಯಮಾಣಸ್ಯ ಚ ಅನುಷ್ಠಾನಸ್ಯ ಪರಿತ್ಯಾಗಃ ವಿವಕ್ಷ್ಯತೆ ವಾ ಇತಿ ವಿಕಲ್ಪ್ಯ ಅತ್ರ ಪಕ್ಷದ್ವಯಂ ಏಕಃ ಅನುಷ್ಠಿತಾನಾಂ ಕರ್ಮಣಾಂ ಪರಿತ್ಯಾಗಃ ಇತಿ ಅಪರಃ ಪಕ್ಷಃ ಕ್ರಿಯಮಾಣಸ್ಯ ಕರಿಷ್ಯಮಾಣಸ್ಯ ವಾ ಅನುಷ್ಠಾನಸ್ಯ ಪರಿತ್ಯಾಗಃ ಇತಿ. ಇತ್ಯುಕ್ತೆ ಅನುಷ್ಠೀಯಮಾನಾನಾಂ ಕರ್ಮಣಾಂ ಪರಿತ್ಯಾಗಃ ಇತಿ. ಪಕ್ಷದ್ವಯಂ ವಿಕಲ್ಪದ್ವಯಂ ವರ್ತತೆ. ತತ್ರ ನ ಆದ್ಯಃ ಇತ್ಯಾಹ. ಆದ್ಯಃ ನ ಸಂಭವತಿ ಇತ್ಯಾಹ. ಕರ್ಮಣೋ ಹಿ ಇತಿ ಮೂಲೆ ಕರ್ಮಣೋ ಹಿ ನಿರ್ವೃತ್ತಾತ್ಮನಃ ದ್ವಾಭ್ಯಾಂ ಪ್ರಕಾರಾಭ್ಯಾಂ ನಿವೃತ್ತಿ ಸಂಭವತಿ. ನಿರ್ವೃತ್ತಾತ್ಮನಃ ಕರ್ಮಣಃ ಇತ್ಯುಕ್ತೆ ಪೂರ್ವಂ ಅನುಷ್ಠಿತಸ್ಯ ಕರ್ಮಣಃ ಯತ್ ಕರ್ಮ ಪೂರ್ವಸ್ಮಿನ್ ಜನ್ಮನಿ ವಾ ಅಸ್ಮಿನ್ ಜನ್ಮನಿ ವಾ ಪೂರ್ವಮೇವ ಅನುಷ್ಠಿತಂ ಭವತಿ ತಸ್ಯ ಕರ್ಮಣಃ ನಿವೃತ್ತಿಃ ಕಥಂ ಭವಿತುಮರ್ಹತಿ ಇತಿ ಚೇತ್ ತತ್ರ ತ್ರಯಃ ಏವ ಪ್ರಕಾರಾಃ ಸಂತಿ. ತೇಷು ತ್ರಿಷು ಪ್ರಕಾರೇಷು ಪೂರ್ವಪಕ್ಷಿಣ
ಅಂಗೀಕ್ರಿಯಮಾಣೌ ಪ್ರಕಾರೌ ದ್ವಾವೇವ ಸ್ತಃ ತಸ್ಮಾತ್ ದ್ವಾಭ್ಯಾಂ ಪ್ರಕಾರಾಭ್ಯಾಂ ನಿವೃತ್ತಿ ಸಂಭವತಿ. ಪೂರ್ವಪಕ್ಷಿಮತೇನ ದ್ವಾಭ್ಯಾಮೇವ ಪ್ರಕಾರಾಭ್ಯಾಂ ನಿವೃತ್ತಿ ಸಂಭವತಿ. ತತ್ಕಥಂ ಆರಬ್ಧಫಲಸ್ಯ ಉಪಭೋಗೇನ ಏಕಃ ಪ್ರಕಾರಃ ಆರಬ್ಧಫಲಸ್ಯ ಉಪಭೋಗೇನ ಯತ್ ಪೂರ್ವಂ ಅನುಷ್ಠಿತಂ ಕರ್ಮ ತದ್ಯದಿ ಆರಬ್ಧಫಲಂ ಚೇತ್ ಇತ್ಯುಕ್ತೆ ಅಸ್ಮಿನ್ ಜನ್ಮನಿ ತಸ್ಯ ಫಲಂ ಆರಬ್ಧಂ ಚೇತ್ ತಸ್ಯ ಉಪಭೋಗೇನ ಏವ ಕ್ಷಯೋ ಭವತಿ ಉಪಭೋಗೇನ ಏವ ನಿವೃತ್ತಿರ್ಭವತಿ. ತದೇವೋಚ್ಯತೆ ಪ್ರಾರಬ್ಧಸ್ಯ ಭೋಗೇನೈವ ಕ್ಷಯಃ ಇತಿ. ಯದಿ ಪೂರ್ವಂ ಅನುಷ್ಠಿತಂ ಕರ್ಮ ಅನಾರಬ್ಧಫಲಂ ಚೇತ್ ಅನಾರಬ್ಧಫಲಸ್ಯ ಅಶುಭಸ್ಯ ಯದಿ ಕರ್ಮ ಅನಾರಬ್ಧಂ ತಾದೃಶಂ ಕರ್ಮ ಯದಿ ಅಶುಭಂ ಕರ್ಮ ತರ್ಹಿ ತಸ್ಯ ಪ್ರಾಯಶ್ಚಿತ್ತೈಃ ನಿವೃತ್ತಿರ್ಭವಿತುಮರ್ಹತಿ. ತತ್ ಅನಾರಬ್ಧಂ ಕರ್ಮ ಯದಿ ಅಶುಭಂ ತರ್ಹಿ ಪ್ರಾಯಶ್ಚಿತ್ತೈಃ ನಿವೃತ್ತಿರ್ಭವತಿ. ಯದಿ ತತ್ ಶುಭಂ ಅನಾರಬ್ಧಂ ಕರ್ಮ ಪೂರ್ವಂ ಅನುಷ್ಠಿತಂ ಅನಾರಬ್ಧಫಲಂ ಕರ್ಮ ಯದಿ ಶುಭಂ ವರ್ತತೆ ತರ್ಹಿ ತಸ್ಯ ನಿವೃತ್ತಿಃ ಪ್ರಾಯಶ್ಚಿತ್ತೈಃ ನ ಭವಿತುಮರ್ಹತಿ. ಕಿಂತು ಯದಿ ತತ್ ಅಶುಭಂ ಕರ್ಮ ತರ್ಹಿ ಪ್ರಾಯಶ್ಚಿತ್ತೈಃ ನಿವೃತ್ತಿಃ ಸಂಭವತಿ. ಏವಂ ಪ್ರಕಾರದ್ವಯಂ ಅಭಿಹಿತಂ. ತತ್ರ ವ್ಯಾಖ್ಯಾನಂ ನಿರ್ವೃತ್ತಾತ್ಮನಃ ನಿಷ್ಪನ್ನಸ್ವರೂಪಸ್ಯ. ನಿರ್ವೃತ್ತಾತ್ಮನಃ ಇತ್ಯಸ್ಯ ಅರ್ಥಃ ನಿಷ್ಪನ್ನಸ್ವರೂಪಸ್ಯ ಇತಿ. ಇತ್ಯುಕ್ತೆ ಪೂರ್ವಮೇವ ಕೃತಸ್ಯ ಕರ್ಮಣಃ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಪೂರ್ವಸ್ಮಿನ್ ಜನ್ಮನಿ ವಾ ಅಸ್ಮಿನ್ ಜನ್ಮನಿ ಏತಸ್ಮಾತ್ ಕಾಲಾತ್ ಪೂರ್ವಂ ವಾ ಯತ್ ಕರ್ಮ ಅನುಷ್ಠಿತಂ ತಸ್ಯ ಕರ್ಮಣಃ ಇತ್ಯಭಿಪ್ರಾಯಃ. ನನು ತತ್ರ ಇದಾನೀಂ ಪ್ರಕಾರದ್ವಯಂ ಅಭಿಹಿತಂ. ತಸ್ಯ ನಿವೃತ್ತೇಃ ಪೂರ್ವಾನುಷ್ಠಿತಸ್ಯ ಕರ್ಮಣಃ ನಿವೃತ್ತೇಃ ಪ್ರಕಾರದ್ವಯಂ ಅಭಿಹಿತಂ. ತತ್ರ ಪ್ರಶ್ನಃ ವ್ಯಾಖ್ಯಾನೆ ನನು ಕ್ಷೀಯಂತೆ ಚಾಸ್ಯ ಕರ್ಮಾಣಿ ತಸ್ಮಿನ್ ದೃಷ್ಟೇ ಪರಾವರೇ ಇತಿ ಜ್ಞಾನಾದಪಿ ಸರ್ವಕರ್ಮನಿವೃತ್ತಿ ಶ್ರೂಯತೆ ಇತಿ. ತತ್ರ ಕಶ್ಚನ ಆಶಂಕತೆ. ತ್ವಯಾ ಪ್ರಕಾರದ್ವಯಮೇವಾಭಿಹಿತಂ ಕಿಂತು ತೃತೀಯೋಪಿ ಪ್ರಕಾರೋ ವರ್ತತೆ ಇತಿ ಆಶಂಕಾ. ಸಹ ಪೃಚ್ಛತಿ ನನು ಕ್ಷೀಯಂತೆ ಚಾಸ್ಯ ಕರ್ಮಾಣಿ ತಸ್ಮಿನ್ ದೃಷ್ಟೇ ಪರಾವರೇ ಇತಿ ಜ್ಞಾನಾದಪಿ ಸರ್ವಕರ್ಮನಿವೃತ್ತಿ ಶ್ರೂಯತೆ. ಜ್ಞಾನಾದಪಿ ಕರ್ಮನಿವೃತ್ತಿರ್ಭವತಿ ಇತಿ ಕೃತ್ವಾ ತೃತೀಯೋಪಿ ಪ್ರಕಾರಃ ವರ್ತತೆ. ತಸ್ಮಾತ್ ಕಥಂ ದ್ವಾವೇವ ಪ್ರಕಾರೌ ಉಕ್ತೌ ಇತಿ ಚೋದ್ಯಂ. ತತ್ರ ಆಹ ತಸ್ಯ ಉತ್ತರಮುಚ್ಯತೆ ತೃತೀಯೋಪಿ ಇತಿ ಮೂಲೆ. ತೃತೀಯೋಪಿ ತ್ಯಾಗಪ್ರಕಾರಃ ಅಕರ್ತ್ರಾತ್ಮಾವಬೋಧಾತ್ ಸತು ಆತ್ಮಜ್ಞಾನಾನ ಅನಭ್ಯುಪಗಮಾತ್ ಭವತಾ ನಾಭ್ಯುಪಗಮ್ಯತೆ. ಯಹ ತೃತೀಯಃ ಪ್ರಕಾರಃ ವರ್ತತೆ ಸಹ ಕೀದೃಶಃ ಇತಿ ಚೇತ್ ಅಕರ್ತ್ರಾತ್ಮಾವಬೋಧಾತ್ ಅಹಂ ಅಕರ್ತ ಅಹಂ ಆತ್ಮ ಅಹಂ ಅಕರ್ತ ಇತಿ ಆತ್ಮಜ್ಞಾನಂ ಕರ್ಮನಿವೃತ್ತೇಃ
तृतीयः प्रकारः अयं प्रकारः भवता न अभ्युपगम्यते। भवता इत्युक्ते पूर्वपक्षिणा अयं तृतीयः प्रकारः नाभ्युपगम्यते एव। कुतः? आत्मज्ञान अनभ्युपगमात्। पूर्वपक्षी आत्मज्ञानं न अभ्युपगच्छति, तस्मात् तस्य कृते तृतीयः प्रकारः नास्त्येव। तस्मात् प्रकारद्वयमेव प्राप्तं तस्य कृते। एतत् प्रकारद्वयम् अन्तरेण अन्यः कोऽपि प्रकारः तस्य नास्ति इत्येतदुच्यते। व्याख्याने भवत्वेवं ततः किम् इत्यत आह। भवत्वेवं प्रकारद्वयं स्याताम्। प्रकारद्वयं स्यात् भवतु नाम द्वौ प्रकारौ स्यातां नाम ततः किम् एवं सति किमायाति तव सिद्धान्ते किं प्राप्तम् इत्यत आह। तत्र इति तत्र यानि अनुपभुक्तफलानि अनारब्धफलानि तानि ईश्वरेणापि केनचिदपि न शक्यन्ते परित्यक्तुम्। यानि आरब्धफलानि तानि भोगेन क्षीयन्ते, किन्तु यानि अनारब्धफलानि कर्माणि सन्ति संचितानि कर्माणि अनुपभुक्तफलानि तेषां कर्मणां फलानि एतावत् न भुक्तानि तादृशानि यानि संचितानि कर्माणि सन्ति तानि ईश्वरेणापि केनचिदपि न शक्यन्ते परित्यक्तुम्। तानि केनचिदपि परित्यक्तुं न शक्यन्ते। तेषां कर्मणां क्षयः केनचित् सम्पादयितुं न शक्यते। तेषु केषाञ्चित् कर्मणां केषाञ्चित् अशुभानां कर्मणां प्रायश्चित्तैः क्षयः प्रायः सम्भाव्यते। तथापि तेषु यानि शुभकर्माणि सन्ति तेषां क्षयः प्रायश्चित्तैरपि न सम्भवति इत्यभिप्रायः। यानि अनुपभुक्तफलानि शुभानि कर्माणि सन्ति तेषां क्षयः ईश्वरेणापि कर्तुं न शक्यते। किमुत जीवेन इत्यभिप्रायः। अग्रे मूले एव अथ आरब्धफलानि त्यज्यन्ते। इदानीं पूर्वपक्षी पृच्छति यदि अनारब्धफलानि न त्यज्यन्ते तर्हि आरब्धफलानि त्यक्तुं शक्यन्ते। यानि कर्माणि आरब्धफलानि सन्ति अस्मिन् जन्मनि आरब्धफलानि सन्ति तानि सर्वाण्यपि कर्माणि त्यज्यन्ते एकस्मिन् जन्मनि इति चेत् तान्यपि न शक्यन्ते त्यक्तुं। सिद्धान्ती ब्रूते तान्यपि त्यक्तुं न शक्यन्ते। यानि आरब्धफलानि कर्माणि सन्ति
तान्यपि त्यक्तुं न शक्यन्ते। इत्युक्ते उपभोगं विना त्यक्तुं न शक्यन्ते। किं कारणम् इति पृच्छति पूर्ववादी। किं कारणं त्यक्तुं न शक्यन्ते इत्यत्र किं कारणम् इत्युक्ते तस्य उत्तरं निर्वृत्तेः इति। निर्वृत्तेः इत्युक्ते तानि कर्माणि पूर्वमेव कृतानि सन्ति। यानि कृतानि सन्ति तानि फलप्रदानं विना न निर्गच्छन्ति, न क्षीयन्ते इत्यभिप्रायः। तत्र मूले व्याख्याया उपभोगप्रायश्चित्ताभ्यां विना निष्पन्नस्य अनिवृत्तेरित्यर्थः। निर्वृत्तेः तत्र निर्वृत्तेः इति पाठः क्लेशापहारण्यनुसारेण वस्तुतः एतद्व्याख्यानुसारेण अनिवृत्तेः इति पाठः अपि भवितुमर्हति। अनिवृत्तेः अस्मिन् व्याख्याने अनिवृत्तेः इति पाठः स्वीकृतः इति भाति। अनिवृत्तेः इति किं कारणम् अनिवृत्तेः इति क्लेशापहारिण्यनुसारेण निवृत्तेः निर्वृत्तेः इति, एतद्व्याख्यानुसारेण अनिर्वृत्तेः अनिवृत्तेः इत्येव साधीया। तत्र यः पाठः मूले वर्तते सः एव साधीयान् पाठः एतद्व्याख्यानुसारेण। अस्माभिः यदि निर्वृत्तेः इति स्वीक्रियते चेत् तर्हि तस्य व्याख्यानमेवं भवति। आरब्धं कर्म पूर्वमेव निर्वृत्तं वर्तते, पूर्वमेव कृतं वर्तते। आरब्धफलं कर्म यत्कर्म पूर्वमेव निर्वृत्तं तस्य परित्यागः उपभोगेन वा प्रायश्चित्तेन वा भवितुमर्हति। तस्य परित्यागस्य अन्यत् साधनं नास्ति इत्यभिप्रायः। इत्युक्ते निर्वृत्तस्य कस्यचिदपि कर्मणः यत् निर्वृत्तं कर्म वर्तते, यत् पूर्वम् अनुष्ठितं कर्म वर्तते, तस्य उपभोगं प्रायश्चित्तं वा अन्तरेण परित्यागस्य अन्यत् साधनं नास्ति इत्यभिप्रायः। अत्र अनिवृत्तेः इत्युक्ते उपभोगप्रायश्चित्ताभ्यां विना निष्पन्नस्य अनिवृत्तेः इत्यर्थः। एतदेव व्याख्याने एतदेव व्यतिरेकमुखेन उपपादयति। निर्वृत्तस्य कर्मणः उपभोगप्रायश्चित्ताभ्यां विना निवृत्तिर्न भवति इत्येतत् व्यतिरेकमुखेन उपपादयति ग्रन्थकर्ता। मूले अनिर्वृत्तं हि चिकीर्षितं कर्म शक्यते त्यक्तुं। यत्कर्म अनिर्वृत्तं वर्तते इत्युक्ते एतावत्पर्यन्तं न कृतम्। अनिर्वृत्तम् इत्युक्ते अननुष्ठितं। यत्कर्म एतावत् अननुष्ठितं, पूर्वम् अननुष्ठितं, किन्तु इदानीं चिकीर्षितं वर्तते। इदानीं तादृशं कर्म मया करणीयम् इति इच्छा वर्तते, मया चिकीर्ष्यते चेत् तादृशं कर्म
त्यक्तुं शक्यते। यत् अनिर्वृत्तं कर्म, अननुष्ठितं कर्म, तादृशं कर्म त्यक्तुं शक्यते। तद्विपरीतेन यद् निर्वृत्तं कर्म तत् त्यक्तुं न शक्यते इत्यभिप्रायः। कुतः अनिर्वृत्तं कर्म त्यक्तुं शक्यते इति चेत् प्रवृत्तिनिवृत्ति प्रति कर्तुः स्वातन्त्र्यात्। प्रवृत्तिनिवृत्तिः प्रति मम स्वातन्त्र्यं वर्तते, कर्तुः स्वातन्त्र्यं वर्तते। करणीयं वा न करणीयं वा इत्यत्र कर्तुः स्वातन्त्र्यं वर्तते। तस्मात् अनिर्वृत्तं कर्म यदि मया न करणीयम् इति चिन्त्यते तर्हि तस्मात् कर्मणः निवृत्तिः सम्भवति, तस्य कर्मणः परित्यागः सम्भवति। किन्तु निर्वृत्ते तु कर्मणि तदसम्भवात्। निर्वृत्ते कर्मणि पूर्वं यत् कर्म कृतं तत्र मम स्वातन्त्र्यं नास्ति। इदानीं न करणीयम् इति चिन्त्यते चेत् तत् त्यक्तुं न शक्यते। निर्वृत्ते तु कर्मणि तदसम्भवात्। तदसम्भवात् इत्युक्ते स्वातन्त्र्यासम्भवात्। कर्तुः तत्र स्वातन्त्र्यं नास्ति। तस्मात् दुरनुष्ठेयः प्रतिज्ञातार्थः पूर्वपक्षिणा यत् प्रतिज्ञातं प्रतिज्ञातार्थः पूर्वपक्षिणा यः अर्थः प्रतिज्ञातः इत्युक्ते काम्यस्य कर्मणः परित्यागः, निषिद्धस्य कर्मणः परित्यागः इति। तत् अनुष्ठातुं न शक्यते। इत्युक्ते प्रथमे विकल्पे यदि प्रथमः विकल्पः स्वीक्रियते, कीदृशः प्रथमः विकल्पः इत्युक्ते निर्वृत्तस्य कर्मणः परित्यागः इति स्वीक्रियते चेत् तद् अनुष्ठातुं न शक्यते। कुतः यत् कर्म पूर्वमेव कृतं तस्य परित्यागः कर्तुं न शक्यते इत्यभिप्रायः। इदानीं द्वितीयः पक्षः स्वीक्रियते। इत्युक्ते अनुष्ठीयमानस्य कर्मणः परित्यागः इति स्वीक्रियते चेत् तदपि न सम्भवति इत्युच्यते। व्याख्यानं तत्र व्याख्यानम् अथ अनुष्ठानस्यैव परित्यागः इति द्वितीयं पक्षं दोषयति। अथ यदि अनुष्ठितस्य कर्मणः परित्यागः न सम्भवति तर्हि अनुष्ठानस्य एव परित्यागः स्यात् इति द्वितीयः पक्षः द्वितीयं पक्षं दोषयति। अत्र प्रतीकग्रहणम् आनन्त्याच्च इत्यस्ति, तत्र अशक्यप्रतिज्ञानाच्च इति प्रतीकग्रहणं साधीयः इति मन्ये। तत्र मूले अशक्यप्रतिज्ञानाच्च अशक्यप्रतिज्ञानाच्च इति संग्रहवाक्यं संग्रहं विवृणोति। न च शक्यते प्रतिज्ञातुं यावज्जीवं काम्यानि प्रतिषिद्धानि च कर्माणि न करिष्यामि इति। यावज्जीवम् अहं काम्यानि प्रतिषिद्धानि च कर्माणि न करिष्यामि इति केनचिदपि प्रतिज्ञातुं न शक्यते।
ಕುತಃ ಸುನಿಪುಣಾನಾಂ ಅಪಿ ಸೂಕ್ಷ್ಮಾಪರಾಧದರ್ಶನಾತ್. ಯೇ ಸುನಿಪುಣಾಃ ಸಂತಿ, ಯೇ ಪಟವಃ ಸಂತಿ, ಕಾಮ್ಯಸ್ಯ ನಿಷಿದ್ಧಸ್ಯ ಚ ಪರಿವರ್ಜನೆ ನಿಷ್ಣಾತಾಃ ಸಂತಿ, ತೈರಪಿ ಏಕಾಂತತಃ ಕಾಮ್ಯಂ ಕರ್ಮ ವಾ ನಿಷಿದ್ಧಂ ಕರ್ಮ ವಾ ಪರಿತ್ಯಕ್ತುಂ ನ ಶಕ್ಯತೆ, ಪರಿಹರ್ತುಂ ನ ಶಕ್ಯತೆ. ಯಹ ನಿಷಿದ್ಧಸ್ಯ ಕರ್ಮಣಃ ಪರಿತ್ಯಾಗೆ ಅತ್ಯರ್ಥಂ ಯತ್ನವಾನ್ ಭವತಿ ತೇನಾಪಿ ಸೂಕ್ಷ್ಮಂ ಕಿಂಚಿತ್ ನಿಷಿದ್ಧಂ ಕರ್ಮ ಅನುಷ್ಠೀಯತೆ ಏವ. ಯೇ ನಿಷಿದ್ಧಸ್ಯ ಕರ್ಮಣಃ ಪರಿತ್ಯಾಗೆ ಪ್ರಯತ್ನಂ ನ ಕುರ್ವಂತಿ ತೈಹಿ ನಿಷಿದ್ಧಂ ಕರ್ಮ ಅನುಷ್ಠೀಯತೆ ಏವ. ಕಿಂತು ಯೇ ನಿಷಿದ್ಧಸ್ಯ ಕರ್ಮಣಃ ಪರಿತ್ಯಾಗೆ ಪ್ರಯತ್ನಂ ಕುರ್ವಂತಿ, ಅತ್ಯರ್ಥಂ ಪ್ರಯತ್ನಂ ಕುರ್ವಂತಿ, ಮಯಾ ನಿಷಿದ್ಧಂ ಕರ್ಮ ನಾನುಷ್ಠೇಯಂ, ಮಯಾ ಕಾಮ್ಯಂ ಕರ್ಮ ನಾನುಷ್ಠೇಯಂ ಇತಿ ಯೇ ಪ್ರಯತ್ನಂ ಕುರ್ವಾಣಾಃ ಸಂತಿ ತೈರಪಿ ಸೂಕ್ಷ್ಮಂ ಕಿಂಚಿತ್ ನಿಷಿದ್ಧಂ ವಾ ಕಾಮ್ಯಂ ಕರ್ಮ ವಾ ಅನುಷ್ಠೀಯತೆ ಏವ ಇತಿ ಕೃತ್ವಾ ಮಯಾ ಯಾವಜ್ಜೀವಂ ನಿಷಿದ್ಧಂ ಕಾಮ್ಯಂ ವಾ ಕರ್ಮ ನಾನುಷ್ಠೀಯತೆ ಇತಿ ಕೇನಚಿತ್ ಪ್ರತಿಜ್ಞಾತುಂ ನ ಶಕ್ಯತೆ ಇತ್ಯಭಿಪ್ರಾಯಃ. ತಸ್ಮಾತ್ ಕ್ರಿಯಮಾಣಸ್ಯಾಪಿ ಕರ್ಮಣಃ ಕಾಮ್ಯಸ್ಯ ವಾ ನಿಷಿದ್ಧಸ್ಯ ವಾ ಪರಿತ್ಯಾಗಃ ಏಕಾಂತತಃ ಕೇನಚಿತ್ ಕರ್ತುಂ ನ ಶಕ್ಯತೆ. ಕಿಂಚಿತ್ ನಿಷಿದ್ಧಂ ಕರ್ಮ ಸರ್ವೈರಪ್ಯನುಷ್ಠೀಯತೆ ಏವ, ಸರ್ವೈರಪಿ ಕಿಂಚಿತ್ ಕಾಮ್ಯಂ ಕರ್ಮ ಅನುಷ್ಠೀಯತೆ ಏವ. ತಸ್ಮಾತ್ ಇಯಂ ಪ್ರತಿಜ್ಞಾ ನ ಯುಜ್ಯತೆ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಅತ್ರ ಸ್ಥಾಪಯಾಮಃ. ಓಂ ಪೂರ್ಣಮದಃ ಪೂರ್ಣಮಿದಂ ಪೂರ್ಣಾತ್ ಪೂರ್ಣಮುದಚ್ಯತೆ ಪೂರ್ಣಸ್ಯ ಪೂರ್ಣಮಾದಾಯ ಪೂರ್ಣಮೇವಾವಶಿಷ್ಯತೆ.